अथ श्रीभूतनाथगीतासु षष्ठोऽध्यायः। श्रीभगवानुवाच माया तु द्विविधा विद्धि विद्या विद्येति भेदतः विद्यया युतया भक्त्या मयोक्तं तु सुसाधितम् अविद्यायुतया भक्त्या जन्मान्यपि भवन्त्यहो शुद्धसात्विकसंयुक्ता विद्या सा विद्धि भूपते रजसा तमसा युक्ता ह्यपरा जन्मदायिनी सा चाविद्या बुद्धिरूपा पुरोभागे तु तिष्ठति विद्या सा च मनोरूपा पश्चाद्भागे तु पार्थिव अतो मयोक्तं पूर्वं तु संस्थातुं शेमुषीं विभो अधोभागे तु चित्तस्य नात्र कार्या विचारणा लीने ब्रह्मणि भो चित्ते विद्या चापि विनश्यति निर्गुणत्वं समाप्नोति सत्यं नृपकुलोत्तम पुण्यकर्मयुता विद्या ह्यविद्या पापसंयुता आस्तिक्यं निश्चयो धैर्यं दयाभूतेषु सर्वदा सन्तोषशीलं चेत्यादि सात्विकं गुणलक्षणं गर्वं मानमसूया च धन्योऽहमिति भावना करोति शुभकर्माणि लोकेभ्यस्तोत्रवाञ्छया ढम्ब इत्यादयो राजन् राजसं गुणलक्षणम् अज्ञानमप्यहर्निद्रा विज्ञानमतिहीनता चापल्यमतिमोहश्च पापकर्मनिधिः सदा इत्यादयस्तु राजर्षे तामसाश्च प्रकीर्तिताः मयोक्तमेतत् संक्षेपात् गुणानां लक्षणं विभो मद्भक्तिस्त्रिविधा प्रोक्ता ह्युत्तमाधममध्यमा निष्कामचेतसा राजन् सर्वनाथ इति स्मरन् सदा मां सर्वभूतेषु दयया पूरिताशयः परोपकारं च वृथा यथाशक्ति करोति यः यो वा मन्नामजापि च मद्भक्तेषूत्तमश्च सः मद्भक्तपूजको यस्तु मत्क्षेत्रं तस्य मानसं विचिन्त्यते च भूमीश समे चोत्तमभक्तियुक् यस्तु सत्यव्रते सक्तः गर्वढम्बादिवर्जितः मिथ्यालापविहीनश्च समे चोत्तमभक्तियुक् भोगेषु सक्तिहीनो यो मत्कथाश्रवणोत्सुकः नित्यो सत्येन वृत्त्यर्थं कर्माणि च करोति भो इत्यादिलक्षणैर्युक्तः समे चोत्तमभक्तियुक् अहं नाशयितुं तेषां धन्यानां संस्मृतिं विभो स्थित्वा हृदि गुरुर्भूत्वा तेषां नृपकुलोत्तम उपदेशं करिष्यामि सम्यक् सत्यं मयेरितं तादृशा निर्गुणो भूत्वा चिद्घनास्ते भवन्ति भो एषणात्रयलाभाय पश्चादौन्नत्यकाङ्क्षया यस्तु मां भजते राजन् समे मध्यमभक्तियुक् प्रारब्धकर्मनाशेवा मत्सेवायाः फलं तु भो तस्याद्य जन्मनि नृप सिद्ध्येन्मुक्तो भविष्यति नो चेज्जन्मान्तरे वापि सा भक्तिः खलु जन्मदा परपीडां समुद्दिश्य माम् अर्चयति तामसः तस्य तत्फलमाप्नोति कश्चिद्भेदोऽस्ति तच्छृणु कस्य नाशं समुद्दिश्य मामर्चयति तामसः सोऽति सद्गुणवान् स्येत् समत्कोपश्च महीपते बाधते प्रातिलोम्येन तं दुष्कर्तारम् एव हि सत्त्वाद्या त्रिविधा भक्तिः संक्षेपात् कथिता मया इतः परं तु राजर्षे श्रोतुमिच्छसि किं वद इति श्रीब्रह्माण्डपुराणे श्रीभूतनाथोपाख्याने श्रीभूतनाथगीतासु भक्तिविभागयोगो नाम षष्ठोऽध्यायः।